श्री अभीष्टदब्रह्मस्तवं नमो हिरण्यगर्भाय ब्रह्मणे ब्रह्मरूपिणे अविज्ञातस्वरूपाय कैवल्यायामृताय च यं न देवा विजानन्ति मनो यत्रापि कुण्ठितं न यत्र वाक् प्रसरति नमस्तस्मै चिदात्मने योगिनो यं हृदाकाशे प्रणिधानेन निश्चलाः ज्योतिरूपं प्रपश्यन्ति तस्मै श्रीब्रह्मणे नमः। कालात्पराय कालाय स्वेच्छया पुरुषाय च गुणत्रयस्वरूपाय नमः प्रकृतिरूपिणे विष्णवे सत्त्वरूपाय रजोरूपाय वेधसे तमसे रुद्ररूपाय स्थितिस्सर्गान्तकारिणे नमो बुद्धिस्वरूपाय त्रिताहङ्कृतये नमः। पञ्चतन्मात्ररूपाय पञ्चकर्मेन्द्रियात्मने नमो मनस्वरूपाय पञ्चबुद्धीन्द्रियात्मने क्षित्यादिपञ्चरूपाय नमस्ते विषयात्मने नमो ब्रह्माण्डरूपाय तदन्तर्वर्तिने नमः। अर्वाचीनपराचीन विश्वरूपाय ते नमः। अनित्यनित्यरूपाय सदसत्पतये नमः। समस्तभक्तकृपया स्वेच्छाविष्कृतविग्रह तव निःश्वसितं देवा तव स्वेदोऽखिलं जगत् विश्वभूतानि ते पादः शिष्णोद्यौ समवर्तत नाभ्या आसीत् अन्तरिक्षं लोमानि च वनस्पतिः चन्द्रमा मनसो जातः चक्षो सूर्यस्तव प्रभो त्वमेव सर्वं त्वयि देव सर्वं स्तोता स्तुतिस्तव्ययिह त्वमेव ईशा त्वया वास्यमिदं हि सर्वं नमोऽस्तु भूयोऽपि नमो नमस्ते इति स्तुत्वा विधिं देवानि पेतुर्दण्डभक्षितौ परितुष्टस्तदा ब्रह्मा प्रत्युवाच दिवौकसः ब्रह्मोवाच यथार्थया नया स्तुत्या तुष्टोऽस्मि प्रणतः सुराः उत्तिष्ठत प्रसन्नोऽस्मि वृणुध्वं वरमुत्तमम् तोष्यत्यनया स्तुत्या श्रद्धावान् प्रत्यगं शुचिः मां वा हरं वा विष्णुं वा तस्य तुष्टः सदा स्वयं दास्याम सकलान् कामान् पुत्रान् पौत्रान् पशून् वसु सौभाग्यमायुरारोग्यं निर्भयत्वं रणे जयम् ऐहिकामुष्मिकान् भोगान् अपवर्गं तथा क्षयम् यद्यदिष्टतमं तस्य तत्सत्सर्वं भविष्यति तस्मात् सर्वप्रयत्नेन पठितव्यस्तवोत्तमः अभीष्टदयिधिख्यातः स्तवोऽयं सर्वसिद्धितः। पद्मपुराणे विष्णुकृतश्रीब्रह्मस्तवम् नमोऽस्त्वनन्ताय विशुद्धचेतसे स्वरूपरूपाय सहस्रभागवे सहस्ररश्मिप्रभवाय वेधसे विशालदेगाय विशुद्धकर्मणे समस्तविश्वार्तिहराय शम्भवे समस्तसूर्यानलतिक्मतेजसे नमोऽस्तु विद्यावितताय चक्रिणे समस्तधिष्ठानकृते सदा नमः। अनादिदेवाच्युतशेखरप्रभो भव्युद्भवद्भूतपते महेश्वर मरुत्पते सर्वपते जगत्पते भुवस्पते भुवनपते सदा नमः। यज्ञेश नारायण जिष्णुशङ्कर क्षितीश विश्वेश्वर विश्वलोचन शशाङ्क सूर्याच्युत वीर विश्व प्रवृत्तमूर्ते मृतमूर्तव्यय ज्वलद्युधाशर्चिनि शुद्धमण्डले ज्वलद्युधाशर्चिनि रुद्धमण्डल प्रदेश नारायण विश्वतोमुख समस्तदेवार्तिहरामृताव्यय प्रपाहि मां शरणगतं तथा विभो वक्त्राण्यनेकानि विभो तवाहं पश्यामि यज्ञस्य गतिं पुराणं
ब्रह्माणमीशं जगतां प्रसूतिं नमोऽस्तु तुभ्यं प्रपितामहाय संसारचक्रक्रमणैरणेकैः क्वचित् भवान् देववराधिदेवः तत्सर्वविज्ञानविशुद्धसत्त्वैः उपास्यसे किं प्रणमाम्यहं त्वाम् एवं भवन्तं प्रकृते पुरस्तात् यो वेद्यसौ सर्वविदां वरिष्ठः गुणान्वितेषु प्रसभं विवेद्य विशालमूर्तिस्त्रिकसूक्ष्मरूपः वाक्पाणिपादैर्विगतेन्द्रियोऽपि कथं भवान् वै सुगतिः स्वकर्म संसारबन्धे निहितेन्द्रियोऽपि पुनः कथं देववरोऽसि वेद्यः मुतादमूर्तं न तु लभ्यते परं वपुर्देवविशुद्धभावैः संसारविच्छित्तिकरैर्यजद्भिः अतो वसीयेत चतुर्मुखत्वं परं न जानन्ति यतो वपुस्ते देवादयोऽप्यद्भुतरूपधारिन् विभावतार्यग्रतरं पुराणम् आराधयेत्यत्कमलासनस्थं न ते तत्त्वं विश्वसृजोऽपि योनिम् एकान्ततो वेत्ति विशुद्धभावः परं त्वगं वेत्मि कथं पुराणम् भवन्तमध्यं तपसा विशुद्धं पद्मासनो वै जनकप्रसिद्ध एवं प्रसिद्ध्यसकृत्पुराणात् सञ्चिन्त्यते नाथ विभुं भवन्तं जानामि नैवं तपसा विहीनः अस्मादृशैश्च प्रवरैर्विवाद्यं त्वां देवमूर्खाः स्वमतिं विभज्य प्रबोद्धुमिच्छन्ति न तेषु बुद्धिः उदारकीर्तिस्वविवेदहीनाः जन्मान्तरैर्वेदविवेकबुद्धिः भवेद्यदा वा यदि वा प्रकाशः तल्लाभलुब्धस्य न मानुषत्वं न देवगन्धर्वपतिः शिवस्य न विष्णुरूपो भगवान् सुसूक्ष्मः स्थूलोऽसि देव कृतकृत्यतायाः स्थूलोऽपि सूक्ष्मः सुलभोऽसि देव त्वद्भाग्यकृत्या नरके पतन्ति विमुच्य देवा भवति स्थिरेऽस्मिन् दस्रेन्द्युवज्ञकमरुत्महीभिः तत्त्वैः स्वरूपैः समरूपधारिभिः आत्मस्वरूपे विततः स्वभावः इति स्तुतिं मे भगवन् ह्यनन्त जुषस्व भक्तस्य विशेषतश्च समाधियुक्तस्य विशुद्धचेतसः त्वद्भावभावैकमनोनुगस्य सदा कृतिस्थो भगवन् नमस्ते नमामि नित्यं भगवन् पुराण इति प्रकाशं तव मेतदीश स्तवं मया सर्वगतिप्रबुद्ध संसारचक्रे भ्रमणादियुक्तां भीतिं पुनर्न प्रतिपालयस्व हिरण्यकशिपुकृतश्रीब्रह्मस्तोत्रम् हिरण्यकशिपुरुवाच कल्पान्ते कालसृष्टेन योऽन्धेन तमसावृतम् अभिव्यणग्जगदिदं स्वयं ज्योतिस्वरोचिषा आत्मना त्रिवृता चेदं सृजत्यवति लुम्पति रजःसत्त्वमोधाम्ने पराय मगते नमः नम आद्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणेन्द्रियमनोबुद्धिविकारैर्व्यक्तिमीयुषे त्वमीशिषे जगतस्तस्तुषश्च प्राणेन मुख्येन पतिः प्रजानां चित्तस्य चित्तेर्मन इन्द्रियाणां पतिर्मगान् भूतगणाशयेशः एवं सप्तदन्तोन्वितनोति तन्वा त्रय्या चतुर्होत्रकविद्यया च त्वमेव आत्मात्मवदामनादिः अनन्तपारकविरन्तरात्मा त्वमेव कालो निमिषो जनानाम् आयुर्लवाद्यावयवैक्षिणोषि कुटस्थ आत्मा परमेट्यजो महाम् त्वं जीवलोकस्य च जीव आत्मा त्वतः परं न परमप्यनेज
यजच्च किञ्चित् व्यतिरिक्तमस्ति विद्याकलास्ते तव नश्च सर्वा हिरण्यगर्भोऽसि मृगतृपुष्टः व्यक्तं विभोस्तोलमिदं शरीरम् येनेन्द्रियप्राणमनोगुणस्त्वं पुंक्ष्वे स्थितो धामनि पारमेट्ये अव्यक्त आत्मा पुरुषः पुराणः अनन्ताव्यक्तरूपेण येनेदमखिलं ततं चिदचित्शक्तियुक्ताय तस्मै भगवते नमः इति श्रीमद्भागवते महापुराणे सप्तमस्कन्धे द्वितीयोऽध्याये हिरण्यकशिपुकृत श्रीब्रह्मस्तोत्रं सम्पूर्णम्।